संस्थानस्थानदो ध्रुवः परब्धि परमस्पष्टतुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिपदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणद प्रणवकृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुभदौक्षजः ऋतुः सुदर्शनकालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामखः नक्षत्रनिर्नक्षत्रे क्षमक्षामः समीरणः यज्ञयुज्यो महेजश्च क्रतुसत्रंसतां गतिः सर्वदर्शि भूत्वात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुपदस्फुरद मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो